शान्तिः शान्तिः शान्तिः। सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् स भूमिं विश्वतो हृत्वा अच्छतिष्ठदशाङ्गुलं पुरुष एवेदकं सर्वं यद्भूतं यच्च भव्यम् उदामृतत्वशेषानः यदन्नेनातिरोहति एतावानस्य महिमा अतो जायङ्गश्च पुरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोद्भवदैत्पुरुषः पादोऽस्येह भवात् पुनः ततो वृष्वग्नं ग्रामत् शासनानशने अभि तस्मात् विराट जायत विराजो अधिपुरुषः सजातो वच्चरिच्छत पश्चात् भूमिमधोपरः यत्पुरुषेण हविषाः देवायज्ञमतन्वत वसन्तो वस्यासीदाज्यं ग्रीष्म इद्मः शरद्दविः सप्तास्यासन् परिदयः त्रिसप्तसमिदकृताः देवायज्ञं तन्वानः अवद्नन् पुरुषं पशुं तं यज्ञं बर्हिषे प्रोक्षन् पुरुषं जातमग्रतः तेन देवा अहिजयन्तः साज्यार्ष्यश्च ये तस्माज्ञसर्वहुतः सम्प्रतं वृषधाज्यं पशेगस्तागश्चक्रे वायुव्यान् आरण्यान् ग्राम्याश्च ये तस्माज्ञसर्वहुतः रजसामानि जिग्निरे चन्दागंसि जिग्निरे तस्माद् यजस्तस्मादजायत तस्मादस्मा अजायन्त एकेचो भयाततः गावो जिग्निरे तस्माद् तस्माज्ञाता अजावयः यत्पुरुषं यततुः यदिदाव्यकल्पयन् मुखं किमस्य कौ बाहु कावोरु पादावुच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यकृतः वोरु ततस्य द्वैस्यः तद्यागं शूद्रो अजायत चन्द्रमामनसो जातः चक्षो सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाभ्या आसीदन्तरिक्षं शीर्षोद्यो समवर्तत तद्यां भूमिर्दिशस्रोत्राद् तदालो लोकागमकल्पयन् वेदाहमेतं पुरुषं महान्तं आदित्यवर्णं तमसस्तु पारे सर्वान् रूपान् विजित्य धीरः नामानि कृत्वा वदन यदास्ति दातापुरस्थाद्यमुदाझार चक्रप्रविद्वान् प्रविशच्यतस्रः तमेवं विद्वानमृत भवति नान्यपन्दायनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् एहनाकं हेमानशजन्ति यत्र पूर्वे साध्या सन्ति देवाः अभ्यसम्भूतपृथिव्यैरसा च विश्वकर्मणः समवर्स्ततादि तस्य त्वष्टापि तद्रूपमेति तत्पुरुषस्य विश्वमाजानमग्रेः वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तमेवं विद्वानमृत भवति नान्यपन्था विद्यते यनाय प्रजाभिर्गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीराः परिजानन्त योनिं मरीचीनां पदमिच्छन्ति वेदसः यो देवेभ्य हतपति यो देवानां पुरोहितः पूर्वो यो देवेभ्य जातः नमोर्चाय ब्राह्मये ऋषं ब्राह्मं जनयन्तः देवा अग्रे तदब्रवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवा असन्वसे ह्रेश्च ते लक्ष्मीश्च पत्न्योः अहोरात्रे पार्श्वे नक्षत्रानुरूपम् अश्विनो व्यार्तम् इष्टं मणिषाणाम् अमं मणिषाणां सर्वं मणिषाणाम् लक्ष्मी चरणलाक्षाक्षाक्षात् श्रीवत्सभक्षिषेक्षमङ्करा सर्वेषां श्रीरङ्गेशाय मङ्गलं स्वच्छिष्टमालिका बन्धगन्धबन्धरजिष्णवे विष्णुचित्तनुजाये गोदाय नित्यमङ्गलं सुन्दराय शुभाङ्गाय मङ्गलाय महोजसे सिंहशैलनिवासाय श्रीनृसिंहाय मङ्गलं मद्रजा किञ्चनत्राणबद्धकङ्कणपाणये विष्णुचित्तनुजाये गोदाय नित्यमङ्गलं उमाकान्ताय कान्ताय कामितार्थप्रदायिने श्रीगिरिसाय देवाय मल्लिनाथाय मङ्गलं नीलाचलनिवासाय नित्याय परमात्मने सुभद्रा प्राणनाथाय जगन्नाथाय मङ्गलं नित्याय निर्वज्या सच्चानन्दचिदात्मने सर्वान्तरात्मने श्रीमद्वेङ्कटेशाय मङ्गलं मङ्गलासाधनपरिमदाचार्य पुरोगमै सर्वैश्च पूर्वैराचार्यै सकृदायास्तु मङ्गलम्।